वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा मस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोस्मि मुनित्रयं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं नित्यं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। अद्य नूतन पाठं किमपि नास्ति। यत्र कुत्रापि सन्देहः वर्तते तत्र किञ्चित् अभ्यासं कुर्मः इति चिन्तयामि। किञ्चित् कुत्र अभ्यासम् इच्छन्ति सर्वे? महोदय, Makar rules. Yeah, that would be helpful. Astu. Today I want to do it this way. Actually, I want your classmates to help you. Okay. Okay. Because it is only a revision. I'd like them to explain whatever doubts for each and everybody. Everybody will participate. One person will ask the others. Like that we will do. Okay. Prathamam kah karoti. Gayatri Mahodaye. Bhavati eva. Astu Mahodaye. I just went out of the, because I couldn't hear. I went out and I came back again. I missed something. No, nothing. Today it is only a revision. Okay. So, from the beginning, all the topics we would be covering. So what you have to do is take one topic and ask questions to the others. Okay, just 1 minute. I'll give 10 minutes for each person. 1 minute, Mahoday. If you need time, then the next person will take. Okay. Harsha Mahoday, Bhavati Karut. Harsha Mahoday अस्ति वा? Acharya Mahoday, I did not listen your instruction. Evam va. Okay. What you have to do is today it is only a revision class. Yes. You have to ask. Take a topic. You have to ask questions in the topic to your classmates. Okay. 10 minutes. You are given 10 minutes. Mahoday? From after the class, from 22, right? After class 22.
Those chapters. Yes. Okay. Whatever is whatever topics we are going to deal for the test today, those topics you will cover. Okay. Mahodaya, so what are the topics that we are going to cover for the test? Only from 22 onwards, is it? The previous ones are all you all know very well, no? You want Included. from the beginning? You want revision from the beginning? No, I think we are good. We're okay, I guess. If you want, we can do that also. No problem. No, I was asking for the test, next week's test, is it from 20th chapter onwards? That's what we thought. If you want from the beginning, then we can add more questions to the question paper. No, I think 1 hour is sufficient. As it is, the homeworks are so long to write. Mahodaya, I'm not sure if we can really cover a lot today if we ask these questions. Maybe No, you no, can I'll help initiate you. it and we will answer those. No, that is there, but let us try this. Asha Mahoday. तृतीया विभक्ति Ah. पुल्लिंग शब्दानि एक वाक्यं वदतु त्रिवचनेषु त्रिषु वचनेषु त्रिषु वचनेषु एकं वाक्यं वदतु starting from Gayatri Mahoday. That is okay. Far right. It is Kasmai. No, she said Tritiya Vibhakti. Tritiya Vibhakti. Trisu Lingeshu. Okay. Trishu Vachaneshu cha. Trishu Vachaneshu. With okay. Balakaha. Balakaha. Should do it fast. Vrikshat patati. No. It is from Tritiya Vibhakti. We need Tritiya Vibhakti. Okay. शिक्षकः बालकेन ताडयति न बालकं ताडयति बालकं see Tritiya Vibhakti is that instrument. Okay. बालकेन Balika chashakena. Balikaya. No. Balika chashakena. Dugdam pipadi. That's samyak. आरक्षक चोरान् दण्डेन ताडयति सम्यक् बालिका जनन्या मन्दिरं गच्छति जनन्या सह मन्दिरं गच्छति जनाः विमानेन प्रयाणं कुर्वन्ति सीता रामेण सह गच्छति Mahodaya, that is also रामेण सह सम्यक् तृतीया एव बालकः कन्दुकेन क्रीडति बालकाः क्रीडन्ति बालकः क्रीडन्ति रामः वनेन गच्छति वनं चमसैः भोजनं बालिकाः चमसैः भोजनं खादन्ति सीता गायिकाभिः गायति गायिकाभिः सह सीता you are saying Sita sings along with them yeah. So
सः, you had to say okay. सः. कल्पना महोदय किञ्चित् वदतु. बालः नौकाय तरति. नौकया तरति. स्त्रीलिङ्गमस्ति किल, आकारान्त स्त्रीलिङ्गमस्ति, अतः नौकया. माधवी महोदय. राजाः बाणैः युद्धं कुर्वन्ति. बाणैः युद्धं कुर्वन्ति. शरैः बाणैः. महोदय बाणैः. एकनिमिषं महोदय. सः द्विचक्रिकाया कार्यालयं गच्छति. द्विचक्रिकया कार्यालयं गच्छति. अत्र स्वाति महोदये अस्ति. प्रथमवारम् अहं महोदय, it's my mistake Mahoday. Again my daughter's name has come. एवं वा. अस्तु. मानवाः हस्तैः खादन्ति. रीटा महोदय वदतु. अहं लेखन्या लिखामि. वयं पुस्तकेन पठामः. वयं sorry, yes, पठामः. तदनन्तरं देवेन पूजयति. देवं. See, whatever in पुष्पेण you can say, अथवा मन्त्रेण. भक्ताः मन्त्रेण देवं पूजयन्ति. Whatever instrument is there in your action, that gets tritiya vibhakti. Understood. अहं नेत्रेण पश्यामि. नेत्रेण अहं उपनेत्रेण पश्यामि. नेत्रेण पश्यामि. अस्तु, सम्यक् एव. युवती पुष्पैः मालां रचयति. अस्तु. अहं तालां कुञ्चिकया उद्घाटयति. उद्घाटय. अहं किल. उद्घाटयामि. Can you speak it again? उद्घाटयामि. Okay. अन्यः कोऽपि? अध्यापकः छात्र महोदय, I am trying means second two बालकः. अध्यापकः बालकाभ्यां पठति. बोधयति. तत्र द्विवचनं मास्तु महोदय. तृतीया विभक्त्यां द्विवचनं न पठितवन्तः किल अत्र, अतः मास्तु. Can I speak? सा छुरिकया शाकानि कर्तयति. छुरिकया शाकानि कर्तयति. छुरिकया. योगेश महोदय अवगतं वा? That means with the knife. अस्तु. हर्ष महोदय भवती अपि एकं वाक्यं वदतु. Okay. Can I try? द्विवचन. बालकौ कन्दुके क्रीडतः. कन्दुकेन. कन्दुके क्रीडतः. अस्तु. इदानीं गायत्री महोदय भवती पृच्छति वा? चतुर्थी विभक्ति पुल्लिंग त्रिषु वचनेषु
त्रिषु लिङ्गेषु वाक्यं। च No, त्रिषु लिङ्गेषु च हा पुल्लिङ्गमेव वा अस्तु पुल्लिङ्गमेव पुल्लिङ्गे पुल्लिङ्गे त्रिषु वचनेषु वाक्यानि करोतु वाक्यानि वदन्तु वदन्तु ओके वाक्यानि वदन्तु हर्ष महोदय एव प्रथमम् न श्रूयते महोदय म्यूट मध्ये अस्ति एवं वा रामः आञ्जनेय अङ्गुल्या ददाति अङ्गुलीयकं वा अङ्गुलीयकं पुनरेकवारं वदतु रामः आञ्जनेय आञ्जनेयाय रामः आञ्जनेयाय रामः आञ्जनेयाय अङ्गुलीयकं ददाति हिना महोदय अहं गुरुवे नमः नमामि गुरवे नमामि इति न कल्पना महोदय गुरवे नमामि सप्तमी न गुरवे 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 इति चतुर्थी एव गुरवे नमः किन्तु अहम् इति न अहम् अस्मत् शब्दस्य चतुर्थी विभक्तिः किं भवति अहं गुरुं नमामि इति वक्तुं शक्यते किन्तु गुरवे नमः तत्र अहम् इति न योजनीयम् धनिकः भिक्षुकेभ्यः धनं भिक्षुकेभ्यः धनं यच्छति धनिकः भिक्षुकेभ्यः धनं यच्छति अस्तु कार्तिक महोदय भवान् वदति वा आं महोदय बालकः पुस्तकेभ्यः पुस्तकालयं गतवान् माधवी महोदय सैनिकः देशाय प्राणत्यागं करोति I don't know if that's the right word. मुरलीधरन महोदय कृष्णः रामाय पुस्तकं ददाति निर्मल महोदय अहम शिक्षकाय लेखनी ददामि शिक्षकाय लेखनीं ददामि प्रीति महोदय माला अग्रजायै भोजनं ददाति प्रिया महोदय अहं शान्ताय नदीतीरे गच्छामि इज दैट करेक्ट महोदय शान्त्यर्थं वा टू गेट पीस तत्र शान्ति शब्दः इकारान्तः किल शान्त्यै इति अहं शान्त्यै नदीतीरं गच्छामि राज महोदय
राज महोदय अस्ति वा? रमेश महोदय? जनक ददाति। पुनरेकवारं वदतु महोदय, न श्रुतम्। जनकः भिक्षुकाय वस्त्रं ददाति। सुन्दरी महोदय? भक्ताः मत्स्येभ्यः दानं ददति। पुनरेकवारं। भक्ताः मन्दिरेभ्यः दानं ददति। योगेश महोदय? जननी पुत्राय मधुरं ददाति। रीटा महोदय? जनकः बालकेभ्यः सङ्गणकानि ददाति। जनकः ददाति। अस्तु, इदानीं गायत्री महोदय, हीना महोदय वा? वदतु महोदय। बालकः जनकाय देवं पूजयति। अस्तु, देवं प्रार्थयति। हीना महोदय, इदानीं भवती प्रश्नान् पृच्छतु। There's one more person today, Arya Shah. आर्या शाह वा? अमी महोदय वा? अमी महोदय। वदतु महोदय, चतुर्थी विभक्त्याम् एकं वाक्यं वदतु। एकनिमिषम्। पुल्लिङ्गेषु दशरथ रामाय आशीर्वादः ददाति। आशीर्वादं ददाति। इदानीं हीना महोदये भवती पृच्छतु। I have to ask the question. पंचमी विभक्ति त्रिवचने त्रिषु वचनेषु वचने वाक्यानि वदतु। त्रिषु वचनेषु वाक्यानि वदतु। वानरः वृक्षात् पतति। आम्रफलं वृक्षात् पतति। आम्रफलं वृक्षात् पतति। हर्षा महोदय? गायत्री। गायत्री महोदय वदतु। अहम् अग्रजात् पुस्तकं स्वीकरोमि। हर्षा महोदय? हर्षा महोदय नास्ति वा? अस्तु, कार्तिक महोदय? अहं म्यूट् मध्ये अस्ति। अहम् उत्पीठिकायाम् उपनेत्रं उत्पीठिकायाम् उपनेत्रं पतति। अहम् इति न तत्र। not aham. Just उत्पीठिकायाः। उत्पीठिका स्त्रीलिङ्गमस्ति किल, अतः उत्पीठिकायाः उपनेत्रं पतति। कार्तिक महोदय वा? आं महोदय। इदानीं रुग्णकाले वयं गृहात् बहिः न गच्छामः। सम्यक्। कल्पना महोदय? गजाः ताडगेभ्यः जलं पिबन्ति। तडागेभ्यः जलं। माधवी महोदय? पुस्तकानि उत्पीठिकाया पतन्ति।
उत्पीठिकायाः उत्पीठिकायाः पतन्ति। मुरलीधरन् महोदय। लक्ष्मणः शत्रुघ्नात् पूर्वः। निर्मल महोदय। बालकः ग्रन्थात् पाठं पठति, श्लोकं पठति। प्रीति महोदय। जननी ग्रामात् आगच्छति। प्रिया महोदय। अहं गृहात् मन्दिरं गच्छामि। राज महोदय। नास्ति। रमेश महोदय। बालकः विद्यालयात् गृहं गच्छति। सुन्दरी महोदय। बालकाः गृहं गच्छन्ति। पुनरेकवारं वदतु महोदय। बालकाः केभ्यः गृहं गच्छन्ति। योगेश महोदय। नारदः कैलासात् आगच्छति। अमी महोदय। जगतः वुहान नगरात् जगतम् आगच्छति। Can you please repeat? Ami Mahoday, can you please repeat that? Virus विषाणुः नगरात् विषाणुः वुहान नगरात् जगतम् आगच्छति। जगति आगच्छति। पीडनं Jagati is in the world. विश्वे अपि उपयोगं कर्तुं विश्वे महोदय I am left. वदतु महोदय। बालकः सोपानात् पतति। इदानीं हीना महोदय अभवत्। हीना महोदय भवती अपि एकवाक्यं उक्तवती किल? कार्तिक महोदय भवान् पृच्छतु। मम अस्तु। सप्तमी विभक्तिः उपयुज्य भविष्यत्काले प्रयोगं कर्तुं कोऽपि प्रयत्नं करोतु। त्रिषु लिङ्गेषु, त्रिषु पुरुषेषु, त्रिषु वचनेषु। अमी महोदय भवती एव आरम्भं करोतु। आं महोदय। सिंगापुरे अहं मुंबई नगरं सिंगापुर नगरात् गमिष्यामि। अत्र सप्तमी विभक्ति प्रयोगं किल? पंचमी विभक्ति मास्तु इदानीं। सिंगापुर नगरे गमिष्यामि। वसामि गमिष्यामि। भविष्यत्कालः किल? अस्तु। नगरं गमिष्यामि इति आगच्छति। तत्र नगरे आपणं गमिष्यामि इति वक्तुं शक्यते। in Singapore I'll go somewhere एवं। Shall I tell? गायत्री। मम जननी प्रातःकाले विदेशात्
विमाने आगमिष्यति आगमिष्यति विमानेन आगमिष्यति किल विमानेन विमानेन आगमिष्यति सप्तमी विभक्ति कुत्र अस्ति तत्र विमाने तत्र सप्तमी विभक्ति व्हाट यू हैव अंडरस्टूड अबाउट सप्तमी विभक्ति विमानेन आगच्छति in the aeroplane विमाने in मम जननी see विमानेन आगच्छति विमानम is the instrument while traveling in the aeroplane she comes न एवं नास्ति तत्र विमानेन एव वक्तुं शक्यते अतः किञ्चित् अन्यद् वाक्यं वदतु कदा आगमिष्यति इति वदतु स्पर्शः I told तत्र विमानेन इति तद् विमानमेव तस्य उपयोगं न करोतु परश्वः आगमिष्यति तदेव अलम् That's what I said. मम जननी विदेशात् परश्वः आगमिष्यति विमाने आगमिष्यति विमाने आगमिष्यति विमानेन आगमिष्यति विमानेन आगमिष्यति अतः विमानं मास्तु अथवा विमाने तिष्ठति इदं विमाने तिष्ठति इदं वक्तुं शक्यते चेत् विमाने विमाने उपविश्य एवं वक्तुं शक्यते I don't understand. Sit in the plane day after tomorrow. That is all. If you are using Vimana to get anywhere, she will come in the flight. If she has to use the plane to get somewhere, then it has to be Tritiya Vibhakti. Okay. Whereas if she is just sitting in the plane on that day, what the plane will do after that is a secondary thing. Okay, okay. Avagatam va. Okay. Thank you. Dhanyavad. Whenever something is used, that should be in Tritiya only. Okay. Avagatam? Okay, okay. Thank you. Astu. Harsha Mahoday. Aham Guruvasare Gruhe Ramayanam Patishyami. Patishyami. Hina Mahoday. फलानि पात्रे स्थापयतु अत्र भविष्यत्कालः भविष्य स्थापयिष्यति स्थापयिष्यति स्थापयिष्यतु कल्पना महोदय अहं विद्यालये अभ्यासं लिखिष्यामि लेखिष्यामि लेखिष्यामि माधवी महोदय ग्रीष्मकाले मम कुटुम्बं समुद्रतीरे गमिष्यामि मम कुटुम्बं गमिष्यति अहं कुटुम्बेन सह गमिष्यामि मुरलीधरन् अग्रिमसप्ताहे गुरुः व्याकरणं पाठयिष्यति निर्मल महोदय जननी पाकगृहे रोटिकां पचिष्यति वा तत्र किं भवति तस्य रूपं जननी तत्तु सम्यगेव पचति तस्य भविष्यत्कालरूपं किम् अस्ति पक्ष्यति पक्ष्यति पुनरेकवारं वदतु महोदय जननी पाकगृहे रोटिकां
पक्ष्यति। प्रीति महोदय। श्वः मम विद्यालये वार्षिकोत्सवं भविष्यति। प्रिया महोदय। श्वः अर्चकः मन्दिरे अर्चिष्यति। श्वः अर्चकः मन्दिरे अर्चिष्यति। अर्चिष्यति। राज महोदय अस्ति वा? नास्ति। नास्ति। रमेश महोदय। सीता रामे सह वनं गच्छति। रामेण सह वनं गच्छति। अतः तत्र वनं गमिष्यति। न तत्र रामेण सह इति रामेण तृतीया आगतं किल? वयं सप्तमी विभक्त्याः अभ्यासं कुर्वन्तः स्मः। लक्ष्मणः रामे अनुजः। रामस्य अनुजः। रामस्य अनुजः। सप्तमी एव प्रयोक्तव्यम्। कालं वदतु महोदय। प्रातःकाले। मम जनकः दिल्ली नगरे परश्वः आगमिष्यति। तत्र नगरम् आगमिष्यति एवं मास्तु। in that city एवं वदतु। in that city he is doing something एवं वक्तुं शक्यते। ओके। मम जनकः दिल्ली नगरे कार्यं करोति। कार्यं करिष्यति। भविष्यत्कालः किल, अतः करिष्यति। Mahoday, going back to the other example, Ramen Saha Vane Gamishyati. वने गमिष्यति। रीटा महोदय। अहं श्वः नाट्यशालायां गमिष्यामि। नाट्यशालायां गमिष्यामि। सुन्दरी महोदय। अहं परश्वः कोयम्बत्तूर् आपणं गमिष्यामि। कोयम्बत्तूर् नगरे वा? नगरे। अस्तु। योगेश महोदय। श्वः बालकः गृहे आगमिष्यति। गृहम् आगमिष्यति इति वक्तुं शक्यते। गृहे गृहकार्यं करोति, करिष्यति, गृहे तिष्ठति। तिष्ठति अत्र पुनः भविष्यत्कालः न आगच्छति किल। श्व बालकः वने गमिष्यति। वने न वनं गमिष्यति एव। वने व्याघ्रं द्रक्ष्यति इति वक्तुं शक्यते। He will see. वने अटिष्यति। अटिष्यति। वने अटिष्यति। वने अस्तु। वने व्याघ्रं द्रक्ष्यति एवं। So in that case, that example doesn't work, right? The Ramena Saha Vane Gamishyati. That's not then Saptami Vibhakti. वनं गमिष्यति एवं। वनं गमिष्यति। वने कुटीरं वने वसति। वने वसति। वने वसति। भविष्यत्कालं वसिष्यति। Gamishyati will be in the forest also, right, Mahodaya? That is right? Vane Gamishyati, in the forest they are walking. In the forest goes. Evam. Gamishyati is going. Going. Oh, okay. So if you want to say Chalishyati. See, vanam gacchati, vanam gamishyati. Vane
किञ्चित् कार्यं करोति, वने धावति एवं वक्तुं शक्यते। वने चरष्यति, चरिष्यति, चरि और चरा, चरिष्यति, चरति, चरिष्यति, चरति, चरिष्यति, चरिष्यति। ओके, थैंक यू, धन्यवाद। Mahoday, what is the Bhavishyat Kalam for Dadati? दास्यति। Mahoday, for Tishtat? स्थास्यति। स्थास्यति. And for upload, how do you say they will upload? Stapayamaha. स्थापयिष्यति, स्थापयिष्यति, स्थापयिष्यति. अस्तु, इदानीं योगेश महोदय, भवान् उक्तवान् वा? आरोपयिष्यति। आरोपयिष्यति, आरोपयति, आरोपयिष्यति। सप्तमी विभक्ति उक्तवान् वा? Yes, I tried. अस्तु, इदानीं कल्पना महोदय, चेत् नो चेत् च एकवाक्यं वदन्तु। चेत् नो चेत्। I will tell. उदाहरणवाक्यं वदतु। Okay. जलम् अस्ति चेत् अहं स्नानं करोमि। अमी महोदय, महोदय, we are still making Bhavishyat Kal. न पुनरेकवारं वदतु महोदय, कल्पना महोदय। चेत् नो चेत् च एकवाक्यं वदन्तु। Okay. चेत् सूर्यं, how do you say rise? सूर्योदयः। सूर्योदयः अस्ति, नो चेत् चंद्र अस्तमी. I'll do it again. Okay, you keep you find out, then you can say till the time others will say. Gayatri Mahoday. No, 1 minute. Hina Mahoday. No, I won't wait. Harsha Mahoday. Okay. Pipasa asti chet. Pibati. No, Pipasa asti chet? Jalam pibati. No chet mastu. Hina Mahoday. I'll tell ma'am. Vadatu. Mitram asti chet. Maya aham vidyaliyam gacchami. No chet na gacchami. Hina Mahoday. लोकयानम आगच्छति चेत ग्रामं गच्छामि नो चेत अहम न गच्छामि no chet that no cheta is halantam no cheta no chet no cheta aham no cheta you are saying chet no chet cheta lokayanam agachati. No. Your sentence is correct, but what you are saying is cheta, that is chet. There is a difference, no? Cheta, ta is complete letter. Chet is halantam. Chet you have to use. Astu. Kartik Mahoday. लोकयानम् अस्ति चेत् बहिः गच्छामः नो चेत्
गृहे तिष्ठामः। कल्पना महोदय। शाकाहारी अस्ति चेत् शाकानि बहुवचनं किल? शाकानि तदा सन्ति। शाकानि सन्ति चेत् भोजनं पचति। पचामि। नो चेत् न पचामि। माधवी महोदय। प्राणवायुः अस्ति चेत् मानवाः जीवितुं शक्नुवन्ति। न चेत् न जीवितुं शक्नुवन्ति। जीवितुं न शक्नुवन्ति। मुरलीधरन् महोदय। कार्यं समाप्तं चेत् भवान् गच्छतु। नो चेत् न गच्छतु और गच्छति। न गच्छन्तु। भवान् गच्छतु, भवन्तः गच्छन्तु। निर्मल महोदय। What is the Sanskrit word for lockdown? Lockdown. न गमनागमनं निरोधः। गमनागमन निरोधः एवं वक्तुं शक्यते। निर्बन्धं। गमनागमनं निषेधः नास्ति चेत् बहिर्गच्छामि, नो चेत् न गच्छामि। सम्यक्। प्रीति महोदय। विरामः अस्ति चेत् नृत्यामि, नो चेत् गायामि। भवती गायति वा? गायिका वा? प्रीति महोदय। What is that? Bathroom एव। अरे महोदय, भवती बहु सम्यक् गायति। भवती बहु सम्यक् गायति। अहं श्रुतवान् यूट्यूब् मध्ये। अस्तु, प्रिया महोदय। दुग्धम् अस्ति चेत् पायसं पचति, नो चेत् न पचति। राज महोदय अस्ति वा? नास्ति। रमेश महोदय। वृष्टि अस्ति चेत् विद्यालयं नास्ति। नो चेत् विद्यालयम् अस्ति। अभी महोदय म्यूट् मध्ये अस्ति। अमी वदतु। छात्रः परीक्षात् समीचीनं करोति चेत् न करोति नो चेत्। एवं मास्तु। What do you want to say? I want to say if you do well in the exams, if not, it's not good. परीक्षायां सम्यक् लिखति चेत्। परीक्षायां in the exam. Okay. छात्रः परीक्षायां सम्यक् लिखति चेत् उत्तम अंकान् प्राप्नोति। He'll get good marks. Okay. उत्तम अंकान् प्राप्नोति। उत्तीर्ण न भवति। For no चेत्, what would you write? Or no चेत् उत्तीर्ण न भवति। What do you mean by उत्तीर्ण? Pass. Okay. Thank you. रमेश महोदय भवतु। रीटा लेखनी अस्ति चेत् गृहकार्यं करोतु, न चेत् न करोतु।
एवं वा तथा न चलति महोदये अन्यलेखनीं स्वीकृत्य करणीयमेव आपण्यः स्वीकृत्य आनीय लेखनीम् आनीय करणीयमेव। रीटा महोदये बुभुक्षा चेत् वयं भोजनं कुर्मः, नो चेत् न कुर्मः अथवा मास्तु। नो चेत् न कुर्मः, मास्तु न सम्यक्, मास्तु अपि वक्तुं शक्यते। सुन्दरी महोदय संस्कृतज्ञानं सम्यक् अस्ति चेत् अहं परीक्षां सम्यक् लिखामि, नो चेत् सम्यक् न अवगतं नो महोदय। चेत् न लिखामि, अस्ति चेत् सम्यक् परीक्षां लिखामि, नो चेत् न लिखामि, अहं न लिखामि। योगेश महोदय कक्षाया अस्ति चेत् विद्यालयात् गच्छति, नो चेत् क्रीडति। पुनरेकवारं वदतु। कक्षाया अस्ति चेत् कक्षा अस्ति चेत् विद्यालयात् गच्छति, नो चेत् क्रीडति। कक्षा अस्ति चेत् विद्यालयं गच्छति, नो चेत् क्रीडति। अस्तु, अग्रिमः माधवी महोदय, इदानीं भवती वदतु। द्वितीया विभक्त्या वाक्यानि वदतु वा? Is it correct? वदति वा? Vadati va. But I want to say, make the sentences. How do I say that? वाक्यानि वदन्तु। Yeah, वाक्यानि I don't want to say रचयन्तु। रचयन्तु। तत् एवमेव लोट्लकारे अपि कर्तुं शक्यते किल? लोट्लकारे वदन्तु, रचयन्तु। But that द्वितीया विभक्त्या, द्वितीया विभक्त्याम्, in द्वितीया विभक्ति, I wanted to say with द्वितीया विभक्ति, make the sentences. द्वितीया विभक्त्यां वाक्यानि रचयन्तु। Is it vibhaktyam or tritiya vibhakti? Using tritiya vibhakti. So I'm saying with dvitiya vibhakti. So that becomes tritiya vibhakti, right? No. In dvitiya like upakaranam, right? So using dvitiya vibhakti. एवं द्वितीया विभक्तिं उपयुज्य. Oh, not dvitiya vibhaktya. विभक्त्या अपि वक्तुं शक्यते। द्वितीया विभक्त्या वाक्यानि रचयन्तु। लोट्लकारे वा? रचयन्तु। लोट्लकारे वा? लट्लकारे वा? लोट्लकारः इस् आज्ञा प्रार्थना। So I was going to say प्रार्थना। द्वितीया विभक्त्या वाक्यानि प्रार्थना तत्र लोट्लकारे इति वक्तुं शक्यते। लोट्लकारे रचयन्तु। अमी महोदय। बालाः श्लोकं पठतु। श्लोकं पठन्तु। बालाः यु आर् सेयिङ्ग् नो बहुवचनं। पठन्तु। You want me to say in bahuvachan?
No, balaha, you said balaha, no? So that is bahuvachana only. Trying to say bala, sorry. Balaha. Bala. Lokam. Pathatu. हाँ, गायत्री महोदय. अनुजा, कृपया दीपाः ज्वलन्तु. अत्र अस्तु, दीपाः ज्वलन्. दीपाः, what did you say? पुनरेकवारं वदतु. ज्वलन्तु. ज्वलतु. ज्वालयतु. See, you are asking somebody to light the lamp. Lamps. Jwalayatu. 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 Okay. Mahoday, prajwalatu. Prajwalayatu. Prajwalayatu. Because you are asking somebody to light that. If it itself is Deepaha jwalati. Okay. Deepaha prajwalati. Prajwalati. Okay. Kintu Deepam प्रज्वालयतु. दीपाः प्रज्वालयतु. दीपाः इति न, दीपान्, तत्र दीपः इति पुल्लिङ्गशब्दः किल. दीपान् प्रज्वालयतु. प्रज्वालयतु. दीपान्. दीपान् प्रज्वालयतु. हर्षा महोदय. बालकः कृपया जलं पिबतु. पिबतु. हिना महोदय. त्वम् एतत् पुस्तकं ग्रन्थालये देहि. ददातु. ददातु. अच्छा. देहि will not come. देहि त्वम् it is there. अत्र लोट्लकार प्रयोगं किल. ददातु. ओके. कार्तिक महोदय, लोट्लकार is request, is it? Request or order एवं. And लट्लकारः is present tense. गच्छति, पिबति, करोति, एतत् सर्वं. भविष्यत्कालः is लृट्लकारः. करिष्यति, लृट्. गमिष्यति, करिष्यति, पठिष्यति, एतत् सर्वम्. अस्तु, कार्तिक महोदय. अहं वाक्यं वदामि वा? वदामि वा? देवताः अमृतं पिबन्ति. लोट्लकारं किल. I can say the same sentence, but Danavaha Amrutam pibanti va. पुनरेकवारं. Oh, okay, Lord, okay, request. I lost my track. अस्तु, अग्रे वदतु. कल्पना महोदये वदतु. भवत्याः कार्यालये कार्यं कुर्वन्तु. भवत्याः कार्यालये कार्यं कुर्वन्तु. कार्यं करोतु. भवत्याः. भवत्याः वा भवत्यः वा? म्यूट् मध्ये. भवत्याः कार्यालये कार्यं करोतु इति आगच्छति. एकवचनमेव. न, भवत्याः षष्ठी विभक्ति उक्तवती वा? भवत्याः प्रथमा विभक्ति भवत्याः वदति वा? भवत्याः प्रथम विभक्ति भवत्याः. भवत्यः भवत्यः कार्यं कुर्वन्तु. तत् सम्यक् एव. अस्तु, माधवी महोदय, मुरलीधरन् महोदय. वदतु वदतु.
Balaka. Okay. I was, Balaka Aksharani Likhantu. Likhantu. But I, okay, Balaka. Balaka. Huh? Plural. Balakaha. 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 Balakaha Aksharani Likhantu. Okay. Thank you. Muralidharan. Sevakah Vastram Prakshalayatu. Nirmal Mahodaya. बालकः पाठं पठतु. Preeti Mahodaya. Sarve mama griham agachantu. When? Sure. Kada. Kada. Sarve agamishyamah. ये मम प्रयत्नं करोतु. I said, teacher, please try. Sarve devam smarantu. Smarantu. Sarve punarekavaram. Sarve desh geetam smarantu. Rashtrageetam. Sarve rashtrageetam smarantu vadantu cha. Gayantu cha. Gayantu. Smarantu gayantu cha. Priya Mahoday. Mahoday, if I want to say, please look at this beautiful scenery. So, Etat sundaram chitram. Pashyatu pashyantu. Pashyatu ekavachanam. Pashyantu bahuvachanam. If you want to say that like like you all do this, you know, like in general terms, how do we say that? Bhavantah sarve kurvantu. But the same example like what Priya Mahoday said, if he wants to say, you all look at this beautiful picture. Sarve pashyantu. Just survey. Okay. Okay. Sarve etat sundaram chitram pashyantu. Bhavantah sarve pashyantu. Bhavantah sarve. Sarve pashyantu. Bhavantah. Astu. Raj Mahodaya nasti. Ramesh Mahodayah. Chatraah grihakaryam kurvantu. Rita Mahodaya. छात्राः उच्चस्वरै श्लोकान् पठन्तु. उच्चैः एवं वक्तुं शक्यते. उच्चैः श्लोकान् पठन्तु. उच्चैः. सुन्दरी महोदय. पुत्री प्रातःकाले ललिता सहस्रनाम स्तोत्रं पारायणं करोतु. योगेश महोदय. सर्वे सुखिनः सन्तु. सम्यक्. अस्तु. इदानीं महोदय एकं प्रश्नम्. If you want to say like you all should do this, is there any different word? न सर्वे एतत् कार्यं कुर्वन्तु. Okay. Mahoday, have you studied bhavati roop? No. Bhavatta? No. Bhavantah, we have not studied. No. Bhavan, bhavantah. Only bhavati, bhavatyah. Etadev padhitam kila? Yes. Ekavachanam, bahuvachanam. Ekavachanam, bahuvachanam. अस्तु. इदानीं मुरलीधरन् महोदय भवान् पृच्छति वा? यत् तत् वाक्यानि उपयोगं यत् तत् वा? यत् तत्
यत् तत् उपयुज्य वाक्यानि रचयन्तु। महोदय यत्र तत्र यत् तत् यत् तत् यत् तत् यत् तत् न पठितवन्तः वा? यत्र तत्र पठितवन्तः वा? आम् आम् महोदय। अस्तु मुरलीधरन् महोदय प्रश्नं भवान् यत् स्मरति तत् अहं ददामि। यत् तत् कक्षायां न पठितवन्तः अतः पठितवन्तः महोदय। आम् यत् तत् पठितवन्तः। We did one full homework on that. सः also included, no? यत् तत् न पठितवन्तः यत् तत् एव यानि तानि पठितवन्तः वा? अस्तु अस्तु। भवान् यत् स्मरति तत् अहं ददामि। तत् अहं वदामि। अस्तु महोदय अहं न जानामि कृपया अर्थ यत् तत् अर्थ वदतु। अत्र वाक्यानि वदन्ति सर्वे तत् श्रुत्वा भवत्याः अवगमनं भविष्यति। अमी महोदय वदति वा? यदा छात्र पाठम् इच्छति। यदा नास्ति यत् तत्। यत् छात्र पाठम् इच्छति पाठं स्मरति। Like if the student wishes to learn, remember. तत्र यत् पाठं छात्रः इच्छति तत् पाठं सम्यक् स्मरति एवं वा? अस्तु गायत्री महोदय। बालकः यत् क्रीडन्ति बालकाः यत् क्रीडन्ति तत् क्रीडाङ्गणम्। तद् यत्र क्रीडन्ति तद् where they play that is playground, no? That is yatra. Okay, yatvara. Okay. Okay. बालकाः यत् क्रीडन्ति तत् कन्दुकम्। महोदय यः पाठं वा यं पाठं वा यत् पाठं वा? फर्स्ट एग्जांपल यं पाठं खलु? आम् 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 यत् पाठं न यत् तत्र यत् न यं पाठं। यं पाठं। What is yam patham? Yam is in Dvitiya or the last class. You said patham Dvitiya vibhakti ekavachanam khalu. So you have to say yam patham. Yat patham na. यत् यत् चिन्तयति तद् भवति तथा वक्तुं शक्यते। यत् चिन्तयति। Can you find in sentence yat chintayati? Patham smarati. Yat पाठं नास्ति तत्र यत् यत् तत्र नपुंसकलिङ्गं यत् इति Shall I tell yam? बालकः यं पाठं पठति तं संस्कृतपाठं न तं संस्कृतपाठं तं भविष्यति तत्रापि तं संस्कृतपाठं भविष्यति तं पाठं संस्कृतं तं संस्कृतपाठं
यः यः उपयुज्य कर्तुं शक्यते वा न वा इति चिन्तयामः। यः पाठः पुस्तके अस्ति तत्र यत् गच्छति तत् मित्रम् इति वक्तुं शक्यते। नपुंसकलिङ्गं when we use yaha, we have to use saha, no? Correct. Saha. Yeah. यः पाठः पुस्तके अस्ति सः पाठः पठतु। यत् चित्रम् अस्ति तत् सुन्दरम्। एवं नपुंसकलिङ्गप्रयोगाणि कर्तव्यानि। यत् तत् इति। अत्र त्रिषु लिङ्गेषु न कर्तुं शक्यते वा? न, यत् इति यः यः इति कर्तुं शक्यते, या इति कर्तुं शक्यते। यत् इत्यत्र नपुंसकलिङ्गम्। अस्तु। The sentence I told, is it wrong or right? पुनरेकवारं वदतु। बालकः यत् पाठं पठति, पाठं तदेव यं पाठम् इदानीं प्रीतिमहोदय उक्तवती किल, यं पाठं पठति संस्कृतपाठं, यां गीतां गायति, एवम् यत् संस्कृतं पठति तां भगवद्गीता। न यत् इति यत् वाहनं गच्छति तत् कार्यानं, तत् लोकयानम्, एवं वक्तुं शक्यते। यत् यत् फलं पतते आम्रफलम्, एवं। महोदय एकवारम् अहं त्रिषु लिङ्गेषु वदामि, सम्यक् अस्ति वा न वा? अस्तु अस्तु अस्तु। यः छात्रः उत्तीर्णः भविष्यति सः मम छात्रः। अस्तु, एतत् पुल्लिङ्गं प्रयोगम्। या छात्रा उत्तीर्णा भविष्यति सा छात्रा मम छात्रा। एतत् स्त्रीलिङ्गं प्रयोगम्। यत् फलम् आम्रवृक्षात् पतति तत् आम्रफलम्। एतत् नपुंसकलिङ्गं प्रयोगम्। यत् तत् या यः सः यं सः न यं सा नास्ति, या सा यं सः प्रथमा विभक्ति महोदये, प्रथमा विभक्त्यां यः सः यः सः यत् तत्। द्वितीया विभक्त्यां यं तं पुल्लिङ्गे। वदतु महोदय। यं पाठं पुस्तके अस्ति। यः पाठः पुस्तके अस्ति। अस्तु मास्तु, यं पाठं पठामि तं पाठं वदतु। वदामि अवगच्छामि, तं पाठं सम्यक् अवगच्छामि। यं पाठम् अहं पठामि तं पाठं सम्यक् अवगच्छामि। यां छात्रां पाठयामि तां उत्तीर्णां भविष्यति। न यां छात्रां पाठयामि
सा उत्तीर्णा भविष्यति। सा उत्तीर्णा भवति। ताम् इति उपयोक्तव्यं चेत् ताम् अहं सम्यक् जानामि। तां सम्यक् जानामि। अस्तु। कल्पना महोदय वदतु। राघवः यत् मन्दिरं गतवान् तत् शिवमन्दिरम्। तत् शिवमन्दिरं, सम्यक्। गायिका यां गीतं यां गीतयति गायति गायन्ति सा, I'll make it simple. अति मधुरम। Excuse me. Geet is Napumsakalingam, right? So yat geetam. So yat geetam. It should be. Yam गीताम् इति वक्तुं शक्यते किल? गीता अथवा कविः यां कवितां पठति, कविः यां कवितां पठति सा कविता सर्वेषां प्रिया कविता इति अपि वक्तुं शक्यते। Yeah, 1 minute, ma'am. If it is yam, it should be coming as tam, right? No, it is not compulsory. No. Oh, it is not compulsory. See, when you are, it depends on your sentence. Okay. Now, Mahodaya said, Karthik Mahodaya said, yam chhatram aham pathayami, yam aham pathayami sa mama chhatra. That is one sentence. Okay. Yam aham pathayami, tam aham samyak janami. Okay. Okay. Sa mama chhatra ityatra prathama vibhakti eva. Okay. So yam gayanti sa यां कवितां गायन्ति तथापि वक्तुं शक्यते। सा कविता बंकिमचन्द्रेण लिखिता एवमपि वक्तुं शक्यते। अग्रे कः वदति? महोदय यत् and yam, they are prathama and द्वितीया विभक्ति. Yam. महोदय इदानीं शृणोतु. That is why तत्र यः सः I know. Then yasa is strilinga. And then द्वितीया if it is द्वितीया पुल्लिंगे द्वितीया विभक्त्यां यम तम Ramam. Ramam is parallel rhyming with Ramam. Yam sarve pujayanti. Yam Ramam sarve pujayanti. Tam ahamapi pujayami. Okay. Sa yam tam. Yam tam. इदानीं अग्रे गच्छामः वा? अन्यवाक्यानि वदन्ति वा? I will say यत् पुष्पं विकसति तत् पुष्पं पाटलम्. One sentence. यः क्रीडाङ्गणे क्रीडति सः मम अग्रजः.
Mahoday, yat spuranti tat nayanam. Nayanam. Mahoday, Shivaha yam varam dadati saha bhaktaha. महोदय यत् सस्यम् उद्भवति तत् धान्यम् तत् धान्यं धान्यं न न एवं नास्ति यत् सस्यं विकसति आम्रफलं वृक्षः भवति सस्यं यत् सस्यम् उद्भवति तत् रमणीयं तद् रमणीयम् इति वक्तुं शक्यते तत् धान्यम् अस्ति न तस्यां तत् धान्यम् इति न that itself is not dhanyam, isn't it? See, when you say yat sasyam udbhavati, in that dhanyam will be there. Yeah, I said that I wanted to say that what small plants are growing up, they are dhanya. Dhanya sasyam. Dhanya sasyani. Dhanya sasyam, dhanya sasyani. Yat sasyani. Yani sasyani udbhavanti, tani dhanya sasyani. Evam vaktum shakyate. Okay. Yam devam archayami jagapalakah. Jagatpalakah. Sah jagatpalakah. Anya kopi? Yat kavyam pathati tat Kalidasasya mahakavyam. Yat kavyam pathati tat Kalidasasya mahakavyam. Mahakavyam. Ha. Samyak. Yat gurum namati. Yaha gurum namati. Yaha gurum namati. Athava yam gurum namati. Sorry? Yam gurum. Yam. What do you want to say? The guru that you are bowing to is Yam gurum. Yam gurum namati tam gurum Adi Shankara asti. Saha guruhu Adi Shankara. But it was yam, right? So yam becomes tam, right? Not compulsory. Oh, okay. Yam and saha, right? It depends on your sentence. Okay. Some gurum, I bow to the guru to whom you bow, I too bow to that guru. Then tam will come. Otherwise, it will be saha guruhu. That guru is Adi Shankara. Okay. So yam gurum namati. Namati. Pujati, right? Because namati will become chaturthi. No, namati. Yam gurum namati samyageva. Namaha agachati kila. Tada eva chaturthi agachati. Okay. Namaha swasti swaha vashatkaraha etat sarvam agachanti. They are all used in Vedas, in Vedic rituals actually. Like doing yajna, yaga and all those things, and doing pitru, tarpanam, all those things they do, no? So for that, such words come. Swasti, swaha, alam, different, for different activity, different words will come. Okay? So, namaha, devaya namaha, there chaturthi. Gurave namaha, chaturthi. Okay? Namami, tad kriyapadam asti. Tada yam gurum namami. Tatha eva. Gurum namami. Namati. Namati. Sa guru Adi Shankara. Adi Shankaracharya asti. एकनिमिषम् महोदय सः यं नमति पितामहः सः पितामहः Tam can come or only Saha should come? Saha Pitamaha. See, tam
पुनरेकवारं वदतु. What do you want to say? Who he is going to? His grandfather. सम्यक् न श्रुतं महोदय, पुनरेकवारं वदतु. Whoever he is going to is his grandfather. He is, you are saying, no? Saha. When you say he is or she is, then he is Saha. Father. Whoever he is going to is grandfather. तद् संस्कृते वदतु. सः यं नमति तं पितामहः. सः पितामहः. तं पितामहः इति नास्ति. तत् तम् इत्युक्ते तत् कर्मपदं भविष्यति. अवगतम्? Yes, thank you. धन्यवाद. आचार्य महोदय, योगेश महोदय से एक प्रश्नः आसीत्. सः पृष्टवान् किम् आसीत् महोदय? आरम्भे मकार रूल्स्. मकार रूल्स्. तत् कोऽपि वक्तुम् इच्छन्ति वा? In English, is it okay? Whenever vowel swara akshara follows, it should be makara. When consonant follows, it should be anuswara. Anuswara. And when the sentence ends, it should be makara. Avagatam va Mahodaya? Do you want me to show it in writing? Yeah, that would be helpful. Astu. Ekanimasham. Let me. Atra. Ekanimasham. Atra, see, when Ramam namami. Ramam. Ekanimasham. Fine, Mother. Ekanimasham. Here, see, after Ramam, this namami ityasti. Na iti tat व्यञ्जनाक्षरम् अस्ति. अतः अत्र एवं लिखन्ति चेत् तद् सम्यक् नास्ति. Here what you will do is Ramam. You will write the anuswara. Evam. See, Ramam namami. You will write like this. Okay? Avagatam? Avagatam.
Then when you write saha agacchati, अथवा सः नास्ति, तम् आह्वयामि, तदा you will write this will go ramam iti. एवं आगच्छति नास्ति, रामम् आह्वयामि. आह्वय, रामम् आह्वय. हियर स्वराक्षरम् अस्ति, अतः रामम् आह्वय एवं. तदनन्तरं वाक्यस्य अन्त्ये मकारः आगच्छति चेत् रामम्. नमामि अहम्, अत्र अहम् इति एवं मकारं लेखितव्यम्. अवगतं वा? अवगतं महोदय, धन्यवादः. Any other doubts? Your question paper is actually very easy. अस्तु, इदानीं समयः अभवत्, समापयामः वा? ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ. अस्तु, धन्यवादः महोदय. धन्यवादः.